अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। श्री राम जय जय राम श्री राम जय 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 राम जय जय राम। नमो नमः मित्राणि, अद्य पुनः वयम् उपस्थिताः सूर्य सिद्धान्तस्य अध्ययन प्रसंगे मध्ये कश्चन विरामः आगतः, यतोहि कक्षापि विलम्बेन स्वीकृता। तर्हि तत्र कारणम् इतोपि एक कारणं भवति। सूर्य सिद्धान्तस्य आधारेण अमित मिश्रेण मया प्रेषितं, मम पार्श्वे प्रेषितं 16 दिनाङ्कस्य अहर्गण साधनम्। तर्हि 16 दिनाङ्क अशोक सिंगल विश्वविद्यालय वर्तते गुरुग्रामे। तत् दक्षिण भारतीय वैदिक विद्वान् वर्तते सन्निधान सुदर्शन महोदयः। तर्हि भवन्तः कदाचित् जानन्ति एव। तर्हि दिनेश जी वर्तन्ते विश्व हिंदू परिषदस्य अध्यक्षाः। ते एव तत्र अध्यक्षत्वेन सन्ति। तर्हि तेषां पार्श्वे एव अहर्गण साधनम् उपस्थापनाय अवसरः मया चितः, परन्तु न लब्धः। तर्हि तत्र अनाहूत अहम् आसम् तत्र, अनेनैव कदाचित् अवसरः न लब्धः। परन्तु अत्र सूर्य सिद्धान्तस्य स्पष्टाधिकारे यः विषयः प्रचलति स विषयः वर्तते चन्द्रस्य स्पष्टागतिः कथं साध्यते। यतोहि चन्द्रस्य स्पष्टागतिः नाम चन्द्रस्य साधनं केवल मंदफल साधनेन एव भवति। यदि मंदफल साधनेन एव चन्द्रस्य साधनं भवति तदा चन्द्रस्य मंदा स्पष्टागतिः भवति। स्पष्टागति तद् वक्तुं न शक्यते, यतोहि अन्येषां ग्रहाणां कृते तु शीघ्रफलाद् मंदाद् सकल मंदफलं सकल शीघ्रफलं संस्कारः भवति। परन्तु अत्र किमस्ति, चन्द्रस्य कृते तथा व्यवस्था नास्ति। चन्द्रस्य कृते केवल मंदफल संस्कारेणैव चन्द्रः स्पष्टतां याति। अतः चन्द्रस्य स्पष्टागति कथं, स्पष्टागति आनयनाय तत्र कथं गच्छेयं, स्पष्टागति आनयनाय कथं गच्छेयं तस्य समाधानम् अत्र उपस्थाप्यते। यतोहि मध्यमाधिकारेण मध्यमागति चन्द्रस्य साधिता, मध्यम चन्द्रमपि साधितं। स्पष्टाधिकारे सा मध्यमागति कथं स्पष्टागति भवितुमर्हति। यथा चन्द्रस्य मध्यमागति मध्यमाधिकारे साधितं, तद्वतेव यथा मध्यमागति मध्यमाधिकारे साधितं, तथा तद्वतेव अत्र स्पष्टाधिकारे स्पष्टागति साधनीया। तर्हि मंदोच्चस्य अपि मध्यमागति तत्र साधिता। मंदोच्चस्य या मध्यमागति मध्यमाधिकारे साधिता, सा गति अत्र साधनीया वर्तते। स्पष्टं कथं मंदस्पष्टागति भवति तस्मिन् विषये अत्र उच्यते। अत्र क्रमशः पश्यामः। एकवारं श्लोकं श्रावयतु माधवन महोदयः। तर्हि श्लोकम् एकवारं श्रावयतु। स्वमन्दभुक्ति संशुद्धा
मध्यभुक्ति निशापतेः दौर्ज्यान्तरादिकं कृत्वा भुक्ता वृणधनं भवेत्। ग्रहभुक्ते फलं कार्यं ग्रह ग्रहवन्मन्दकर्मणि दूर्ज्यान्तरगुणा भुक्तिः तत्त्वनेत्रोद्धृता पुनः जी समन्दपरिधि समन्दपरिगुक्षुण्य समन्दपरिदिक्षुण्णा भगणांशोद्धृता कलाः कर्क्यादौ तु धनं तत्र मकराद मकरादावरणं स्मृतम्। जी। अत्र श्लोक संख्या सप्तचत्वारिंशत् अष्टचत्वारिंशत् मध्ये यत् उपदिष्टं तत् भवति मंद स्पष्ट गतौ मंद स्पष्ट गतौ संस्कार क्रमः कः भवति तेषां कर्माणाम् अत्र उपस्थापनम् अत्र भवति। अत्र चन्द्रस्य मध्यभुक्ति इत्युक्ते चन्द्रस्य मध्यमा गति स्वमन्दभुक्ति मंदभुक्ति स्वमन्दभुक्ति इत्युक्ते चन्द्रस्य मध्यमा गति या वर्तते चन्द्रस्य मंदोच्चस्य या मध्यमा गति वर्तते अतः गतिद्वयम् अत्र उपस्थापितं मित्राणि। अर्थम् एकं भवति चन्द्रस्य मध्यमा गति अपरश्च भवति चन्द्रस्य चन्द्रस्य मंदोच्चस्य मध्यमा गति तदा स्वमन्दभुक्ति संशुद्धा स्वमन्दभुक्ति संशुद्धा क्रियन्ते कुतः मध्यभुक्ति निशापतेः मध्यभुक्ति यः वर्तते ततः स्वमन्दभुक्तिः विशोध्यते। तर्हि टिप्पणी पुस्तिकायां लेखितुम् अपि शक्यते तर्हि लिखन्तु एकवारम्। चन्द्रस्य मध्यमा गति चन्द्रस्य मध्यमा गति ऋणं चन्द्रोच्चस्य मध्यमा गति तदा किं लभ्यते संशुद्धा क्रियन्ते तदा तद्भवति मंदस्पष्टा गति। लिखतु। अत्र अग्रे किं भवति अग्रे भवति दोर्जान्तरादिकं कृत्वा दोः नाम भुज भुजज्यायाः अंतरादिकं कृत्वा भुजज्यायाः अन्तं कृत्वा केषां भुजज्यायाः अन्तं कृत्वा मध्यमा गति चन्द्रस्य और चन्द्रस्य मंदोच्चस्य मध्यमा गति अनयोः अनयोः अन्तरं क्रियते दोर्जान्तरादिकं तदा किं भवति यस्यैतादृशं गति कृत्वा वक्ष्यमाण प्रकारेण दोर्जान्तरगुणाभुक्ति इत्यादि कृत्वा चन्द्रस्य मध्यगतौ यद् वर्तते चन्द्रस्य मध्यगति या वर्तते तत्रैव संस्कारः भवति। कृष्णाय नमः। अस्तु मित्राणि अत्र किमस्ति उच्च नामक स्थानं वर्तते उच्च नामक
स्थानं वर्तते। समेषां ग्रहाणाम् उच्च नामक स्थानं वर्तते। उच्च नामक स्थानं नाम उच्चः सर्वान् ग्रहान् प्रेरयति, आकर्षयति वा। कथं प्रेरयति? उच्चे आकर्षणं भवति। उच्चे आकर्षणं भवति। उच्च आकर्षणत्वात् ग्रहाः आकर्षिता भवति। अतः आकर्षणमपि समेषां ग्रहाणां पृथक् पृथक् वर्तते, एकस्मिन् स्थाने न वर्तते। केचन धनं वाञ्छति, केतं किमपि व्यावहारिकदृष्ट्या, परन्तु अत्र ग्रहा किं ग्रहाणां तु केवल गति भवति। ग्रहाणाम् अष्टधा गति भवति। अष्टधा गति प्रभाविता भवन्ति उच्च नामक आकर्षणेन। अतः उच्च नामक आकर्षणं यदा भवति, उच्चे यदा आकर्षणं भवति, उच्चत्वात् ग्रहाः प्रेरिता भवन्ति। ग्रहेषु या गति भवति पूर्वापरा गति, तत्तद् कारणं भवति उच्च नामक स्थानं। तर्हि पूर्वापरा गति कथं? मया पूर्वमेव उपस्थापितं स्यात्, परन्तु धनञ्जय मिश्रः नूतनः, अनेनैव मया अत्र पुनः एकवारं कक्षा। टेक्निकल प्रॉब्लम है। रिपोर्टमन जी, जी गुरुदेव। कुछ तकनीकी। तो कहाँ कहाँ तक देखा है आपने? कहाँ तक सुना और देखा? रिपोर्टमन जी, बोलिए। सर्वान् ग्रहान् उच्च आकर्षणं भवति, उससे वहां तो उसके आगे चल रहे थे। उसके बाद जब मैंने स्क्रीन शेयर की तो नहीं दिखा क्या? नहीं नहीं गुरुदेव। अच्छा, चलो एक बार दिखा देता हूँ। तरी मुझे लगता है इसमें जूम में थोड़ा टेक्निकल प्रॉब्लम ज्यादा आ रही है। गुरुजी भी कह रहे थे कि दूसरी कोई एप्लीकेशन से करो, तो किससे करें एक बार रिपोर्टर मुझे पता करके बताइए, ताकि उसी से किया जाए। अब यहां देखिए। अब अत्र पश्यन्तु मित्राणि, अत्र हर्षा माइनर लिखितः। हर्षा माइनर नाम सप्तषि कोचाब यत्र लिखितः कोचाब माइनर। हर्षा द्वयं भवति, हर्षा माइनर, हर्षा मेजर। हर्षा मेजर अपि इतोपि अन्यत्र वर्तते। पोलैरिस यत्र वर्तते, पोलैरिस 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 नाम नॉर्थ पोल। यत्र मध्ये मध्ये यद बिंदु वर्तते, मध्ये पश्यन्तु, अत्र मध्ये यद बिंदु वर्तते तद् भवति ध्रुवतारायाः स्थानं। ततः परितः कश्चन बिंब विशेषः दृश्यते, श्वेतवर्णीय। तर्हि कदाचित् एषः कदम्बतारा भवति। यतोहि कदम्बतारायाः आधारेण अस्माभिः क्रान्तिवृत्तस्य ज्ञानं भवति। इतः यावत् अन्तरं भवति ध्रुव उत्तरी ध्रुवस्थानात्, उत्तरी ध्रुवतारातः यावत् अन्तरम् एतस्य भवति तावदेव भवति जिनांशः 24 अंशात्मकम्। परन्तु यदि सम्पूर्णं बिम्बं स्वीकुर्मः तदा एतस्य मानं किञ्चित् न्यूनमेव दृश्यते। परन्तु यावत् प्रथम बिम्बं वर्तते, प्रथम बिम्बं नाम अत्र एकवारं कारयामि। इतः एतावत् पर्यन्तं यावत् एतद् बिम्बम् एव स्वीकुर्मः तर्हि बहितः 10 अंशात्मकं। तर्हि अस्मिन् बिम्बस्य 24 अंशाः कदाचित् एवम् अस्ति। अतः किं किं भवति, ध्रुवतारातः
जिनांशन्तरैः कदमतारायाः स्थानं भवति। कदमतारायाः भ्रमणेनैव राशिचक्रस्य निर्माणम् अस्माभिः क्रियते। अतः अत्र सप्तर्षिः भवति। सप्तर्षेः दायित्वं वर्तते यत्र ग्रहाण तत्र ध्रुवपरितः तेषां सप्तर्षीणां भ्रमणं कदाचित् भवेत्। यतोहि 24 होरात्मके काले तेषां भ्रमणं ध्रुवतारा परितः एव भवति। अतः अत्र सप्तर्षेः भ्रमणेन एव, परन्तु अत्र मया अत्र पूर्वस्यां दिशि यद् वर्तते स्थानं तद्वत् एव अत्र लिब्रा पश्यन्तु। तुला राशि वर्तते, उपरि विर्गो राशि वर्तते, कन्या राशेः स्वरूपम्, अत्र वृश्चिक राशेः स्वरूपम् अस्ति किञ्चिदधः। अत्र सूर्यः, वामे सूर्यः अस्ति। तर्हि अत्र पूर्वस्यां दिशि अस्ति, पश्चिमायां दिशि अपि वर्तते। अत्र ग्रहाणां प्रागतित्वं कथं ज्ञायते तत् पश्यन्तु। सूर्यः यत्र स्थितः भवति ततः एकंशात्मकमेव तस्य अग्रे गमनं भवति एकस्मिन् दिने। यत्र सूर्यः स्थितः अस्ति ततः एव एकंशात्मकं तस्य स्थितिः अग्रे भवति। अग्रे नाम, तर्हि पश्यन्तु, यत्र M9 लिखितं वा यत्र M8 लिखितं, M8 अधः अस्ति, उपरि M9 वर्तते। तर्हि सूर्य यत्र अस्मिन् समये अस्ति, यदि किंचित् कालान्तरे पश्यामः तदा तस्य स्थितिः किंचित् अधः भवति। अधः नाम अधः किमर्थं? यतोहि ग्रहाणां राशीनां स्वरूपम् अत्र पश्यन्तु। उपरि कन्या राशि, तत्र अधः तुला राशि, इतोपि अधः भवति वृश्चिक राशि, एवमेव धनुराशि। समेषां राशीनां स्थानानि तु पृथक् पृथक् भवन्ति। एवमेव क्रमशः उपरि पूर्वस्यां दिशि अधुना तुला लग्नं भवति, तत्पश्चात् भवति लग्नं वृश्चिक लग्नं, किंचित् कालान्तरे वृश्चिक लग्नं भवति। वृश्चिक लग्नं यदा भवति तदा वृश्चिक लग्न संबंधी कार्याणि कुर्मः। अत्र भवति तुला राशेः मेलनम् अत्र भवति पूर्वस्यां क्षितिजे। अतः यत्र पूर्वस्थानं भवति तत्र राशेः स्थानं नास्ति। अतः साक्षात् एव तत्र इष्टस्थाने साक्षात् एव तत्र स्थानं पूर्वस्यां दिशि अस्ति। अत्र वामभागे तुलाराशेः स्वरूपं यद् वर्तते तद् किञ्चित् दक्षिणे तुलाराशेः स्वरूपम् अस्ति। अतः केषाञ्चन ग्रहाणां स्वरूपं वामे अपि भवितुमर्हति। अतः पूर्वतः सन्निकषा यः भागः भवति वामे दक्षिणे वा, तत्रैव पूर्वस्यां दिशि राशीनाम् उदयम् इति अवगम्यते। यतोहि तत्र कारणं भवति स्वस्वस्थानस्य। यदि कदाचित् यत्र अक्षांशः न भवति वा रेखांशः यत्र न भवति, रेखांशः अस्माकं भवति प्रायः 30 अंशानां अक्षांशः भवति। यदि अक्षांशः कदाचित्, क्षमामि पुनः, अक्षांशः भवति तत्र प्रायः 30 अंशानां, रेखांशः भवति तदपेक्षया अधिकमेव। परन्तु रक्षांशस्य आधारेण एव अक्षांशस्य स्थितिः तु उत्तरा दक्षिणा एव। यत्र लिबरा लिखितम् अत्र पश्यामः एकवारं, तेन किं भवति।
किञ्चिदुपरि तस्य स्थानमस्ति तर्हि वृश्चिक लग्नं तत्र प्रचलति यत्र अक्षांश शून्यमस्ति रेखांशः यदा अस्माभिः तत्र स्थापितः इतोपि पश्यामः एकवारम् अत्र पूर्वस्यां दिशि अत्रापि तादृशी स्थितिः वर्तते। अस्तु, अस्माकं लक्ष्यस्य पूर्तिः तु अनेनैव जायते। यतो हि विर्गो यत्र लिखितः कन्या राशेः स्वरूपम् अधः भवति, तुला राशेः स्वरूपम् अधः भवति, वृश्चिक राशेः स्वरूपम्। तर्हि तुलातः सूर्यस्य सञ्चरणं वृश्चिक राशौ भवति, वृश्चिकतः अग्रे धनुराशौ तस्य सञ्चरणं भवति। तर्हि उपरि यद् वर्तते राशीनाम् उदयं यथा भवति, उदयं नाम इतस् कन्या राशि तुला राशेः उदयम् अत्र पूर्वक्षितिजे प्रचलति, ततः पराग कन्या राशेः तर्हि उदयमासीत्। तत्पश्चात् किञ्चित् होरानन्तरम् अत्र स्कॉर्पियो नाम वृश्चिक राशेः ततः पश्चात् तत्र दर्शनं भवति। अतः अनेनैव क्रमेण मित्राणि, अनेनैव क्रमेण अत्र राशीनाम् उदयमानानि भवन्ति। अस्मिन्नेव क्रमे यत्र मर्करी लिखितः, मर्करी पराग भवति, वृश्चिक राशौ कदाचित् तस्य स्थितिः वर्तते, किञ्चित् अधः सूर्यस्य स्थितिः वर्तते। अत्र अनेनैव कारणेन अत्र किमस्ति, सूर्यस्य गमनम् अस्मिन्नेव क्रांतिवृत्ते नाम य अस्माभिः कल्पितः निर्धारितः तत्र वस्तुतः सूर्यः स्वकक्षायां भ्रमति, परन्तु गणनायाः कृते क्रांतिवृत्ते एव गणना अस्माभिः क्रियते। अतः सूर्य क्रांतिवृत्ते भ्रमणं यथा करोति ततः यत्र एक्लिप्टिक यत्र लिखितम्, एक्लिप्टिक नाम दीर्घवृत्ताकार कक्षा, अन्योः मध्ये एक्लिप्टिक दीर्घवृत्ताकार कक्षा यथा अस्ति तावदेव अत्र किं भवति, दीर्घवृत्ताकार कक्षायां सूर्यादिग्रहाणां भ्रमणम् अस्ति। यदि सूर्यादिग्रहाणां भ्रमणं क्रांतिवृत्ते अस्ति तदा क्रांतिवृत्तस्य केन्द्रं भूकेन्द्रं यतो हि भास्कराचार्येण उक्तं भूमेः मध्ये खलु बवलस्यापि मध्यं यतः स्यात्, यस्मिन् वृत्ते भ्रमति कचरो नास्ति मध्यं कुमध्ये, भूस्थोदिष्टा न हि पश्यति। तर्हि तत्र किमुच्यते, भूमेः मध्ये खलु बवलस्यापि मध्यं यतः स्यात्। भूमेः मध्ये यः भवति तदेव क्रांतिवृत्तस्य राशिचक्रस्य केन्द्रम् अस्ति। राशिचक्रस्य केन्द्रं क्रांतिवृत्तस्य केन्द्रं तु एकमेव। यदि सूर्यस्य केन्द्रमपि तद्वत् एव स्वीकुर्मः तदा
सूर्यस्य कदापि संस्कारः यथा मध्यमा गति अस्माभिः साधिता सा एव स्पष्टा गति भवति सूर्यस्य कृते, परन्तु तथा न क्रियते। यतोहि सूर्य भ्रमति स्वकक्षायां, गणना क्रियते क्रान्तिवृत्ते। कदाचित् इतोपि द्रष्टव्यं वर्तते, इतोपि पश्यामः। यतोहि शास्त्रे यद् उल्लिखितं तत्र यदि अस्माकं दृष्टि न गच्छेत् तदा कुत्रचित् प्रमादः जायते। अतः क्रान्तिवृत्ते सूर्ये भ्रमति इति लिखितं, यदि इति लिखितं स्यात् तदा सूर्यः तु क्रान्तिवृत्ते न भ्रमति। यदि क्रान्तिवृत्ते सूर्ये भ्रमति चेत् तदा सूर्यस्य कृते मन्दफलसंस्कारः मा भवतु, कोऽपि संस्कारः नापेक्षितः। परन्तु अत्र सूर्यसिद्धान्ते भगवता सूर्येण प्रबोधितम्। अत्र साक्षात् भगवता सूर्येण उक्तं यत्र सूर्यस्य कृते अपि केवल मन्दफलसंस्कारः तत्र क्रियते, यतोहि तत्र साक्षात् एव उल्लिखितं स्यात्। तत्र एतद्दाद्ये कुजादीनां चतुर्थे चैव कर्मणि मान्दं कर्मेकम् अर्केन्दोर्भौमादीनाम् अत्युच्यते। अर्कस्य इन्दोः कृते केवल मन्दफलसंस्कारः एव अपेक्षितः, केवल मन्दफलसंस्कारः एव क्रियते, न तु अन्य संस्काराः। अतः सूर्यस्य कृते मन्दफलसंस्कारः अत्र विहितः। कदाचित् तेनेव सूर्य कदाचित् स्वकक्षायां भ्रमति। यदि सूर्यस्य कृते मन्दफलसंस्कारः न क्रियते चेत् तदा सूर्यस्य मध्यमा स्थितिः आहर्गण अनुपातेन अस्माभिः यथा आगतः तस्यैव ज्ञानं भवितुमर्हति। वस्तुतः ग्रहण प्रसंगे तु राहु केतवश्च मध्यमा गति एव स्वीक्रियता। ग्रहण प्रसंगे सूर्यस्य मध्यमा गति एव स्वीकृता वर्तते। ग्रहण प्रसंगे राहु केतवश्च स्पष्टा गति न गृह्यते। राहोः मध्यमा स्थितिः यथा अस्ति तत्रैव भवति, मध्यमा स्थितिः द्वारा एव तस्य ज्ञानं भवति। परन्तु अन्येषां ग्रहाणां सूर्यचन्द्रयोः तु सम्पातस्थानं वर्तते। सम्पातस्थानमेव, यतोहि क्रान्तिवृत्ते सूर्ये भ्रमति, चन्द्रः भ्रमति स्वविमण्डले नाम चन्द्रस्य विमण्डले। चन्द्रः भ्रमति तत्र चन्द्रस्य विमण्डले चन्द्रः भ्रमति। इतोपि सूर्यः क्रान्तिवृत्ते भ्रमति। अनयोः वृत्तयोः मेलनं यत्र पूर्वस्यां दिशि पश्चिमायां दिशि भवति तस्यैव संज्ञा वर्तते। पूर्वी सम्पातस्य नाम राहु इति संज्ञा, पश्चिमी सम्पातस्य नाम केतु इति संज्ञा वर्तते। पूर्वी सम्पातः पश्चिमी सम्पातस्य भवति संज्ञा। पूर्वी सम्पात स्थानं ग्रहणस्य साधनाय मध्यमा गति यथा अस्माभिः मध्यमाधिकारेण साधितः सा एव स्वीकरणीया। तद्वत् यथा पश्चिम दिशि यथा भवति सम्पात स्थानं क्रांतिवृत्त चन्द्रविमण्डलयोः तद स्थानं वर्तते केतु। यतोहि तत्र केवल पातस्य साधनमेव तत्र उपस्थापितं। यदि पूर्वी पातः अस्ति तदा पश्चिमे पातः ततः एव षड्राशि अभ्यन्तरे स्यात् एव। यतोहि द्वयोः वृत्तयोः मेलनेनैव मेलनं पूर्वस्यां दिशि पश्चिमायां दिशि भवत्येव। यदि समानान्तर द्वयोः वृत्तयोः मेलनम् अस्माभिः क्रियते तदा तयोः मेलनस्थानयोः मध्ये पूर्वस्यां दिशि मेलनं पश्चिमायां तयोः अन्तरं तु अशीत्यादिके शतमंशान्तरं षड्भान्तरं तत्र भवत्येव। अतः यदि राहुकेत्वश्च स्थिति ग्रहण साधने यदि मध्यमा एव स्वीक्रियते तदा सूर्यचन्द्रयोः अपि कदाचित् मध्यमा गति एव स्वीकरणीया। यतोहि
यदि सूर्यस्य स्पष्टा गति चन्द्रस्यापि स्पष्टा गति स्वीकुर्मः तदा किमर्थं राहो कृते तत्र स्पष्टा गति न गृह्यते तत्र अन्वेषणीयम् अन्वेषणस्य विषयोऽयं विद्यते तद् अन्वेषणीयं ये अन्वेषयन्ति ते इतोपि जानेयुः अत्र किं पश्यामः अत्र पश्यामः मित्राणि अत्र सूर्यस्य कृते केवल मन्दसल फल संस्कारः विहितः यदि क्रांतिवृत्ते सूर्ये भ्रमति तदा तदा मंदफल संस्कारस्य आवश्यकता एव नास्ति परन्तु यदि सूर्य दीर्घवृत्ते भ्रमति अर्थात वृत्तेन भ्रमति दीर्घवृत्ते भ्रमति तदा तस्य कृते केवल केवल मंदफल संस्कारः अपेक्षितः परन्तु अस्माकं मनीषिभिः वृत्तद्वारा एव दीर्घवृत्तस्य ज्ञानं कथं भवेत् इति यतोहि पथद्वयं सर्वदा प्रचलति वैज्ञानिकानां पथम् अस्माकं मनीषीणां पथम् अस्माकं मनीषिभिः सूत्रत्वेन अस्माकं कृते ज्ञानं ददाति ये वैज्ञानिकाः भवन्ति तेषां कार्यं भवति चक्षुभ्यां यद् दृश्यते यतोहि पांचभौतिक तत्वे तेषां कार्यं भवति पांचभौतिक शरीरे अतः तेषां प्रचार प्रसारः अपि अधिकः तेनैव भवति प्रचार प्रसारः तेषां वैज्ञानिकानाम् अधिकमेव भवति यतोहि ते पांचभौतिक शरीरे एव कार्यं कुर्वन्ति परन्तु अस्माकं मनीषिभिः किम् अस्माकं मनीषिभिः तथा न क्रियन्ते ते तु समाज कल्याणाय एव कार्यं कुर्वन्ति अतः ये समाज कल्याणाय एव गुप्त रूपेण मंत्रं ददाति अतः अस्माकं मनीषिभिः यद् क्रांतिवृत्ते एव सूर्ये भ्रमति इति उक्त्वा तत्र संस्कारः तत्र कथं भवेत् मध्यमा गति भुक्त्वा सूर्यः यदि यत्र स्यात् तदा कथं संस्कारः कर्तुं शक्यते संस्कारः कथं क्रियते तस्य उपस्थापनम् एवमेव चन्द्रस्य कृते अपि तथा व्यवस्था भवति चन्द्रस्य स्पष्टागति साधनाय अयं कल्पः अत्र विहितः वर्तते स च कः कल्पः अत्र स्वमन्दभुक्ति संशुद्धा स्वमन्द नाम चन्द्रस्य मध्यमा गति या वर्तते तस्य विशोधनं क्रियते कुतः निशापतेः मध्यभुक्ति या वर्तते ततः विशोधनं क्रियते यदि विशोधनं क्रियते चेत् तदा किं भवति अस्तु अत्रैव विरमामः किञ्चित् पठित्वा अग्रे कक्षा स्वीकुर्मः एतावत् अत्र एतस्य प्रयोजनं वर्तते मित्राणि अत्र प्राग् यदा यदा उच्चे आकर्षणं भवति उच्च आकर्षणत्वात् ग्रहाः पूर्वस्यां दिशि सञ्चरन्ति तेन एव यदि पश्चिम दिशि ग्रहाः सन्ति चेत् इत्युक्ते किम् तर्हि आकाशस्य भागद्वयं वर्तते एकः भागः भवति पूर्वस्यां दिशि अपरस्य भागः भवति पश्चिमायां दिशि यः भागः वर्तते यदि ततः तस्य भागस्य किञ्चित् सन्निकषा यदि ग्रहः अस्ति चेत् अर्थात् एतस्य उपस्थापनम् अत्र मेषादि केन्द्रे यदि मेषादि केन्द्रं यदि अस्ति केन्द्रस्थानं कथं प्राप्तं केन्द्रं स्थानं प्राप्तं मध्यम सूर्यस्य मंदोच्चात् यदि सूर्यस्य मध्यम सूर्य विशोध्यते सूर्यस्य मंदोच्चात् यदि सूर्यस्य मध्यम सूर्य यदि विशोध्यते चेत् तदा अनयोः मध्ये यावद् अन्तरं भवति तावदेव अन्तरं भवति मंदफल नामक
केन्द्रम, क्षमामि, केन्द्रम, मन्दकेन्द्रम, मन्दकेन्द्र तस्य संज्ञा वर्तते। मन्दकेन्द्रम नाम सूर्यस्य सूर्यस्य किं भवति, मंदोच्चात विशोधनं क्रियते सूर्यस्य मध्यमा स्थितेः, तदा मन्दकेन्द्रं भवति। मन्दकेन्द्रं मेषादि षड्राशिषु स्यात्, तदा पूर्वस्यां दिशि आकर्षणं भवति उच्चस्य। परन्तु यदि तुलादि केन्द्रे पश्चिम दिशि तुलादि केन्द्रं यदि अस्ति, तुलादि केन्द्रं किमर्थं, तुलादि केन्द्रं यतो हि तुलादि केन्द्रं नाम यदि सूर्यस्य केन्द्रं मन्दकेन्द्रं यदि प्राप्तं, मन्दकेन्द्रं कथं प्राप्तं, सूर्यस्य मंदोच्चात सूर्यस्य मध्यमा स्थिति यदि विशोध्यते चेत तदा सूर्यस्य मन्दकेन्द्रं प्राप्तं। यदि मन्दकेन्द्रं तुलादि राशिषु स्यात्, तदा आकर्षणं तुलादिषु भवति। अत्र मेषादि केन्द्रं यदि भवति, तदा मन्दफलस्य संस्कारः योजनीयम्। अत्र मन्दफल अस्माभिः यद् प्राप्तं तस्य योजनं क्रियते वा वियोजनं क्रियते, तत्सम्बन्धी ज्ञानम् अत्र उपस्थाप्यते। किमर्थं, मेषादि केन्द्रं यदि अस्ति, मेषादि केन्द्रं नाम केन्द्रं तु सर्वेषां ग्रहाणां स्वस्व उच्चः निर्धारितः, उच्चात् मध्यम ग्रहाणां स्थितिः यदि विशोधनीया चेत् तदा किम् अस्ति, तदा विशोधनेन यद् अस्माभिः प्राप्तं भवति, यद् मानम् अस्माभिः प्राप्तम् अस्ति, तद् मानं भवति मन्दकेन्द्रत्वेन। मन्दकेन्द्रं यदा अस्ति, मन्दकेन्द्रस्य स्थिति द्वारा एव तस्य मन्दफलस्य योजनं भवति वा वियोजनं, तस्य ज्ञानम् अत्र अस्माभिः कल्प्यते। यदि मेषादि केन्द्रं स्यात् तदा धनं संस्कारः, यदि तुलादि केन्द्रं स्यात् तदा ऋण संस्कारः अत्र अस्माभिः क्रियते। पुनः एकवारम् उच्चे आकर्षणं भवति इति पूर्वमेव उक्तम्। उच्चे आकर्षणं भवति, पूर्वस्यां दिशि ग्रहाणाम् आकर्षणत्वात् ग्रहाणां पूर्वस्यां दिशि यथा गमनं भवति, तत्र कारणं भवति उच्चः एव कारणम्। अतः उच्चेन एव धन संस्कारः ऋण संस्कारश्च भवति। परन्तु यदि पूर्वस्यां दिशि इत्युक्ते यदि आरूढ़ लग्नं कश्चन एकः कर्मः फलित ज्योतिषे, माधवन महोदय कदाचित् केरले एका आरूढ़ लग्नस्य प्रयोगः कदाचित् स्यात् एव। लाल किताब भवति आरूढ़ लग्नपदेः स्थितिः यतः ततः अष्टम राशिः आरूढ़ भवति। यादगी प्रश्ने तु अन्यः कश्चन क्रमः। तर्हि सुधीश जी, तत्र इतोपि मया कुत्रचित् दृष्टं मेषलग्नः एव आरूढ़ लग्नः, मेषलग्नमेव। पद उपपद कुण्डल्यां तु कश्चन क्रमः विशेषेण उपदिष्टमेव, परन्तु अत्र यथा मेषलग्नमेव सर्वदा आरूढ़ लग्नं भवति इति लाल किताब नामक पुस्तकं भवद्भिः यदि पठ्यते चेत्, लाल किताब नामक पुस्तके तत्र किं तत्र उच्यते, तत्र लाल किताब नामक ग्रन्थे तत्र अरुण संहितायाः रूपेण तस्य पृथक् नामत्वेन व्यवहारे प्रचलति। तर्हि तत्र किमुच्यते, तत्र मेषलग्नमेव सर्वदा आरूढ़ लग्नम् अस्ति। तर्हि लग्नं किमपि भवतु, यदि सूर्य पंचमे अस्ति चेत् तदा स्वगृही एव। यदि सूर्यः पंचम भावे अस्ति चेत् तदा स्वगृही एव। यदि सूर्य मेष लग्ने अस्ति चेत् तदा
ते उच्चमेव अनुमनन्ति यतो हि मेष राशौ सूर्यस्य उच्चः तथा ते ते लाल किताब अध्येतारः ते वर्तन्ते ते तथाम अनुसरन्ति परन्तु अत्र यो यत्र स्थितः अस्ति तस्य स्थानं पृथक् पृथक् स्यात् तस्य स्थानेनैव तस्य लग्नमपि पृथक् पृथक् स्यात् तस्य लग्नस्य आधारेणैव फलमपि पृथक् पृथक् स्यात् अतः तस्य फलस्य सम्यक् ज्ञानाय स्वस्थानस्य ज्ञानं भवेत् यदि यदि स्वस्थानं यत्र अस्ति तत्रैव यदि उपविश्य कार्यं कुर्मः चेत् कार्यं कुर्मः नाम यदि कर्माणि कुर्मः चेत् इत्युक्ते फलानि ततः एव उपविश्य अस्माभिः लभ्यते कथं कथं तस्य ज्ञानं भवति यतो हि स्थान अभिप्रायिकेव दिशा स्थान अभिप्रायिकेव दिशा भवति स्थानस्य महत्त्वं वर्तते स्थानस्य महत्त्वं वर्तते यदि स्थानस्य महत्त्वम् अस्ति स्थानस्य आधारेण ग्रहाणां स्पष्टीकरण प्रक्रिया अस्माभिः उच्यन्ते एव अतः अत्र किं मध्यमा गति द्वारा स्पष्ट ग्रहाणां साधनं कथं भवितुमर्हति यतो हि मध्यम गतौ यदि संस्कारः क्रियते चेत् तदा अर्थात मध्यम ग्रहे यदि मंदफलस्य संस्कारः क्रियते चेत् तदा तस्य साधनम् अत्र अस्माभिः क्रियते प्राप्यते वा अनेनैव क्रमेण अत्र ग्रहाणां साधन प्रक्रिया अस्माभिः ज्ञायते अत्र मेषादौ केन्द्रे यदि स्यात् केन्द्रं मेषादौ स्यात् तदा पूर्वस्यां दिशि आकर्षणं यदि तुलादि केन्द्रे स्यात् केन्द्रं तुलादौ यदि स्यात् तदा पश्चिमायां दिशि मेषादौ यदि केन्द्रे भवति तदा धन संस्कारः तुलादौ यदि केन्द्रे अस्ति तदा ऋण संस्कारः अस्माभिः क्रियते अनेनैव क्रमेण मंदफल संस्कारः अत्र विहितः चन्द्रस्य कृते अपि तत्र मंदफल संस्कारः करणीयम् एकवारं पठित्वा आगच्छन्तु श्वः एतस्मिन् विषये इतोपि उद्बोधनं भविष्यति शास्त्रवचनानाम् अनुपालनं कुर्मः शास्त्रवचनं यदा अस्ति तस्य अनुपालनम् अस्माकं दायित्वं वर्तते अतः अत्रैव विरम्यते ओ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 सर्वेभ्यो नमो नमः श्वः मिलामः।